श्री गणेशाय नमः। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमाविष्टामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशे तु गजाननः द्वादशैतानि नामानि प्रसन्नय्य पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरप्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं षड्विधमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे सङ्कटनाशन महागणपतिस्तोत्रं सम्पूर्णम्। श्री गणेशाय नमः। मुदाकरातमोदकं सदा विमुक्तिसाधकं कलादलावतं सुखं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भरचकं नताशुभाशुनाशकं नमामि तं विनायकं न देतरातिभीकरं न बोधितार्थभास्वरं नमस्सुरारिनिर्भरं नताधिकापरुद्धरं सुरेश्वरं गिरीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेदरोदरं वरं वरेवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरयशस्करं मनस्करं नमस्कृता नमस्करोमि भास्वरम् अकिञ्चनातिवादनं चिरन्तरोक्तिवादनं पुरारिपूर्वनन्दनं सुरारिगर्वशर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं सिद्धान्तकान्तदन्तकान्तिमञ्चकान्तकात्मजम् अचिन्तरूपमन्तहीनमन्तराय कुन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योन्महं प्रगायति प्रभातके हृदिस्मरं गणेश्वरम् अरोगता मदोषता सुसाहित्युः सुपुत्रता समाहितायुरश्रभूतिमभ्युपैति सोत्थिरा समाहितायुरश्रभूतिमभ्युपैति सोत्थिरा। इति श्रीमच्छङ्कराचार्यविरचितं गणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्।